प्रणम्य शिरसा देवं नारायणमशेषकम्। रमावक्षोजकस्तूरी पङ्गमुद्रितवक्षसम्। सर्वशास्त्रार्थतत्त्वज्ञः पाराशर्यस्तपोधनः। हिताय सर्वजगतां नारदं मुनिमब्रवीत्। ज्ञानविद्याविशेषज्ञं कर्पूरधवलाकृतिम्। वीणावादनसन्तुष्टमानसं मरुतां परम्। हिरण्यगर्भसम्भूतं हिरण्याक्षादिसेवितम्। पुण्यराशिं पुराणज्ञं पावनीकृतवित्तकम्। श्रीव्यासोवाच। देवर्षे नारद श्रीमन् साक्षात् ब्रह्माङ्गसम्भव। भवानशेषविद्यानां पारकस्तपसां निधिः। वेदान्तपारकः सर्वशास्त्रार्थप्रतिभोज्ज्वलः। परब्रह्मणि निष्णातः सच्चिदानन्दविग्रहः। जगद्धिताय जनितः साक्षादेव सदुर्मुखात्। हन्यन्ते भवता दैत्या दैत्यारिभृतविक्रमैः। कालोऽनुग्रहकर्ता त्वं त्रैलोक्यं त्वद्वशेन च। मनुष्यार्षयो देवास्त्वया जीवन्ति सत्तम। कर्तृत्वे लोककार्याणां वरत्वे परिनिष्ठितः। पृच्छामि त्वामशेषज्ञं निदानं सर्वसम्पदाम्। सर्वसंसारनिर्मुक्तं सिद्धनं शान्तमानसम्। यः सर्वलोकहितकृत्यं प्रशंसन्ति योगिनः। इदं चराचरं विश्वं घृतं येन महामुने। स्पृहयन्तश्च यत्प्रीत्यै यस्मै ब्रह्मादिदेवताः। निर्माणस्थितिसंहारा यतो विश्वस्य सत्तम। यस्य प्रसादात् ब्रह्माद्या लभन्ते वाञ्छितं फलम्। दारिद्र्यनाशो जायेत यस्मिन् श्रुतिपथं गते। विवक्षितार्थनिर्वाह मुखान् निःसरतीह गीः। नृपाणां राज्यहीनानां येन राज्यं भविष्यति। अपुत्रः पुत्रवाण्येन वन्ध्या पुत्रवती भवेत्। शत्रूणामचिरान्नाशो ज्ञानं ज्ञानैषिणामपि। चातुर्वर्ग्यफलं यस्य क्षणाद्भवति सुव्रत। भूतप्रेतपिशाचाद्या यक्षराक्षसमन्नगाः। भूतज्वरादिरोगाश्च यस्य स्मरणमात्रतः। मुच्यन्ते मुनिशार्दूल यद्वाखिलजगद्धृताः। तदेतदिति निश्चित्य सर्वशास्त्रविशारद। सर्वलोकहितार्थाय ब्रूहि मे सकलं गुरो। विद्युक्तस्तेन मुनिना व्यासेनामिततेजसा। बद्धाञ्जलिपुटो भूत्वा सादरं नारदो मुनिः। नमस्कृत्य जगन्मूलं लक्ष्मीकान्तं परात्परम्। उवाच परमप्रीतः करुणामृतधारया। आप्याययन्मुनेन् सर्वान् व्यासादीन् ब्रह्मतत्परान्। श्रीनारद उवाच। बहिरन्तस्तमश्चेदज्योतिर्वन्दे सुदर्शनम्। येनाव्याहतसङ्कल्पं वस्तु लक्ष्मीधरं विदुः। अस्य श्रीसुदर्शनसहस्रनामस्तोत्रमहामन्त्रस्य अहिर्बुद्ध्यो भगवान् ऋषिः। अनुष्टुप्छन्दः। श्रीसुदर्शनमहाविष्णुर्देवता। रं बीजं। हुं शक्तिः। फट्कीलकम्। रां ह्रीं रूं रैं रौं रः इति मन्त्रः। श्रीसुदर्शनप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ रूं मध्यमाभ्यां नमः। ॐ रैं अनामिकाभ्यां नमः। ॐ रौं कनिष्ठिकाभ्यां नमः। ॐ। शिखायै वषट्। ॐ ह्रैं बलाय कवचाय हुम्। ॐ ह्रौं वीर्याय अस्त्राय फट्। ॐ रः तेजसे नेत्रत्रयाय वौषट्। अथ दिग्बन्धः। ॐ ठं ठं पूर्वां दिशं चक्रेण बध्नामि। नमश्चक्राय हुं फट् स्वाहा। ॐ ठं ठं आग्नेयीं दिशम्। ॐ ठं ठं यां यां दिशम्। ॐ ठं ठं नैऋतीं दिशम्। ॐ ठं ठं वारुणीं दिशम्। ॐ ठं ठं वायवीं दिशम्। ॐ ठं ठं कौबेरीं दिशम्। ॐ ठं ठं ऐशानीं दिशम्। ॐ ठं ठं ऊर्ध्वां दिशम्। ॐ ठं ठं अधरां दिशम्। ॐ ठं ठं सर्वां दिशं चक्रेण बध्नामि। नमश्चक्राय हुं फट् स्वाहा। इति दिग्बन्धः। ध्यानम् कल्पान्तार्कप्रकाशं त्रिभुवनमखिलं तेजसा पूरयन्तं रक्ताक्षं पिङ्गकेशं रिपुकुलभयदं भीमदंष्ट्राट्टहासं शङ्खं चक्रं गदाब्जं पृथुधरमुसलं चापपाशाङ्कुशादीन् बिभ्राणं दोर्भिराद्यं मनसि मुररिपोर्भावये चक्रराजम्। शङ्खं चक्रं गदाब्जं शरमसिमिषुधिं चापपाशाङ्कुशादीन् बिभ्राणं वज्रखेटं हलमुसललसत् कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्यायेक्षत्कोणसंस्थं सकलरिपुजन प्राणसंहारचक्रम्। ॐ कल्याणगुणसम्पन्नः कल्याणवसनोज्ज्वलः कल्याणाचलगम्भीरः कल्याणजनरञ्जकः कल्याणदोषनाशश्च कल्याणरुचिराङ्गकः कल्याणाङ्गदसम्पन्नः कल्याणाकारसन्निभः करालवदनोत्रासी करालाङ्गो भयङ्करः करालतनुजोद्दामः करालतनुभेदकः करञ्जवनमध्यस्थः करञ्जदधिभोजनः करञ्जासुरसंहर्ता करञ्जमधुराङ्गकः खञ्जनानन्दजनकः खञ्जनाहारजूषितः खञ्जनायुधवृद्दिव्य खञ्जनाखण्डगर्वहृत् खरान्तकः खररुचिः खरदुःखैरसेवितः खरान्तकः खरोदारः खरासुरविभञ्जनः गोपालो गोपतिर्गोप्ता गोपस्त्रीनाथरञ्जकः गोचारुणतनुर्गोजो गोचारातिकृतोत्सवः गम्भीरनाभिर्गम्भीर गम्भीरार्थसमन्वितः गम्भीरवैद्यमरुतो गम्भीरगुणभूषितः धनरामो धनरुचिर्घनगम्भीरनिस्वनः घनाघनौ घनासी च घनसन्तानदायकः। घनरोचिर्घनचरो घनचन्दनचर्चितः। घनहेतिर्घनभुजो घनोऽखिलसुरार्चितः। नकारावधिविभवो नकारो मुनिसम्मतः। नकारवीतसहितो नकाराकारभूषितः। चक्रराजश्चक्रपति चक्राधीशश्चक्रभूः। चक्रसेव्यश्चक्रधर चक्रभूषणभूषितः। चक्रराजरुचिश्चक्र चक्रपालनतत्परः। चक्रधृच्चक्रवरद चक्रभूषणभूषितः। सुचक्रधिः सुचक्राख्यः सुचक्रगुणभूषितः। विचक्रश्चक्रनिरतः चक्रसम्पन्नवैभवः। चक्रदश्चक्रधश्चक्र चक्रराजपराक्रमः। चक्रनादश्चक्रचर चक्रगश्चक्रपाशकृत्। चक्रव्यापी चक्रगुरुः चक्रहारी विचक्रभृत्। चक्राङ्गश्चक्रमहितः चक्रवाकगुणाकरः। आचक्रश्चक्रधर्मज्ञः चक्रगश्चक्रमर्दनः। आचक्रनियमश्चक्रः सर्वपापविधूननः। चक्रज्वालश्चक्रधरः चक्रपालितविग्रहः। चक्रवर्ती चक्रदायी चक्रकारी मदापहः। चक्रकोटि महानादः चक्रकोटिसमप्रभः। चक्रराजवनचरः चक्रराजान्तरोज्ज्वलः। चञ्चलारातिदमनः चञ्चलस्वान्तरोमकृत्। चञ्चलो मानसोल्लासी चञ्चलाचलभासुरः। चञ्चलारातिनिरतः चञ्चलाधिकचञ्चलः। छायया किल तापग्नः छायामदविभञ्जनः। छायाप्रियोऽधिकरुचिः छायावृक्षसमाश्रयः। छायान्वितश्छाययाख्य छायाधिकसुखप्रदः। छायाम्बरपरीदानः छायात्मा जनमुञ्चितः। जलजाक्षी प्रियकरो जलजानन्ददायकः। जलजासिद्धिरुचिरो जलजालसमोभरः। जलजालपसंस्तुत्यो जलजातायमोदकृत्। जलजाहारचतुरो जलजाराधनोत्सुकः। जनकस्तुतिसन्तुष्टो जनकाराधिताधिकः। जनकामोदनपरो जनकानन्ददायकः। जनकाज्ञानसन्तुष्ट हृदयो जनकार्चितः। जनकानन्दजननो जनकृच्छदयाम्बुजः। जञ्जामारुतवेगाढ्यो जञ्जामारुतसङ्करः। जञ्जामारुतसम्राटो जञ्जामारुतविक्रमः। न्यकाराम्बुजमध्यस्थो न्यकारकृतसन्निधिः। टङ्कधारी टङ्कवपुः टङ्कसंहारकारकः। टङ्कचिह्नसुवर्णाभः टङ्कारधनुरुज्ज्वलः। टङ्काराग्निसमाकारः टङ्काररवमेदुरः। टङ्कारकीर्तिभरितः टङ्कारानन्दवर्धनः। डम्बसंहति संहर्ता डम्बसन्ततिवर्धनः। डम्बदग्डम्बहृदयो डम्बदण्डनतत्परः। डिम्बदृग्डिम्बगृग्डिम्बो डिम्बशोधनतत्परः। डिम्बपापहरो डिम्ब सम्भावितपदाम्बुजः। डिम्बरोद्यत्कटम्बाजो डमरुद्यानतत्परः। डमरुद्भवसंहर्ता डमरुद्भवनन्दनः। दाडिमीवनमध्यस्थो दाडिमीकुसुमप्रियः। दाडिमीफलसन्तुष्टो दाडिमीफलवर्जितः। धक्कामनोहरवपुः धक्कारवविराजितः। धक्कावाद्येषु निरतः धक्काधारणतत्परः। डकारबीजसम्पन्नो डकाराक्षरमेदुरः। ढकारमद्य सदनो ढकारविहितान्त्रकः। नकारबीजवसद् नकारवसनोज्ज्वलः। नकार अधिकधीराङ्गो नकाराराधनप्रियः। तरलाक्षी महाहत्ता तारकासुरहृत्तरिः। तरलोज्ज्वलहाराढ्यः तरलस्वान्तरञ्जकः। तारकासुरसंसेव्यः तारकासुरमानितः। तुरङ्गवदनस्तोत्र सन्तुष्टहृदयाम्बुजः। तुरङ्गवदन श्रीमान् तुरङ्गवदनस्तुतः। तमः पटलसञ्छन्नः तमः सन्ततिमर्दनः। तमोनुतो जलशयः तमः संवर्धनो हरः। सवर्णमद्य संवासी सवर्णवरभूषितः। सवर्णबीजसम्पन्नः सवर्णरुचिरालयः। दरभृद्रससाराक्षो दरहृद्यरवञ्चकः। दरपुल्लाम्बुजरुचिः दरचक्रविराजितः। दधिसङ्ग्रहणव्यग्रो दधिपाण्डरकीर्तिभृत्। दध्यन्नपूजनरतो दधिवामनमोदकृत्। धन्वे धनप्रियो धन्यो धनाधिपसमर्चितः। धरो धरावनरतो धनधान्यसमृद्धितः। धनञ्जयो धनाध्यक्षो धनदो धनवर्जितः। धनग्रहणसम्पन्नो धनसम्मतमानसः। धनराजवनासक्तो धनराजयशोभरः। धनराजमदाहर्ता धनराजसमीडितः। धर्मगृद्धर्मगृद्धर्मे धर्मनन्दनसन्नुतः। धर्मराजो धनासक्तो धर्मज्ञाकल्पितस्तुतिः। नरराजानायत्तो नरराजाय निर्भरः। नरराजस्तुतगुणो नरराजसमुज्ज्वलः। नवतामरसोदारो नवतामरसेक्षणः। नवतामरसाहारो नवतामरसारुणः। नवसौवर्णवसनो नवनाथदयापरः। नवनाथस्तुतकरो नवनाथसमाकृतिः। नालिकानेत्रमहितो नालिकावलिराजितः। नालिकागतिमध्यस्थो नालिकासनसेवितः। पुण्डरीकाक्षरुचिरः पुण्डरीकमदापहः। पुण्डरीकमुनिस्तुत्यः पुण्डरीकसुरुद्युतिः। पुण्डरीकप्रभारम्यः पुण्डरीकनिभाननः। पुण्डरीकाक्षसन्मानः पुण्डरीकदयापरः। परपरागजल्वपुः परानन्दः परात्परः। परमानन्दजनकः परमानाधिकप्रियः। पुष्कराक्षकरोदारः पुष्कराक्षः शिवङ्करः। पुष्करव्रातसहितः पुष्करारवसंयुतः। फट्कारतस्तूयमानः फट्काराक्षरमध्यगः। फट्कारध्वस्ततनुजः फट्कारशरणसङ्गतः। फलाहारस्तुतफलः फलपूजाकृतोत्सवः। फलदानरतोऽत्यन्त फलसम्पूर्णमानसः। बलस्तुतिर्बलाधारो बलभद्रप्रियङ्करः। बलवान् बलहारी च बलयुग्वैरिभञ्जनः। बलदाता बलधरो बलराजितविग्रहः। बलाद्बलो बलकरो बलासुरनिषूदनः। बलरक्षणनिष्णातो बलसम्मोददायकः। बलसम्पूर्णहृदयो बलसंहारदीक्षितः। भवस्तुतो भवपतिः भवसन्तानदायकः। भवध्वंसी भवहरो भवस्तम्भनतत्परः। भवरक्षणनिष्णातो भवसन्तोषकारकः। भवसागरसञ्छेत्ता भवसिन्धुसुखप्रदः। भद्रतो भद्रहृदयो भद्रकार्यसमाश्रितः। भद्रश्रीचर्चिततनुर्भद्रश्रीदानदीक्षितः। भद्रपादप्रियो भद्रो ह्यभद्रवनभञ्जनः। भद्रश्रीगानसरसो भद्रमण्डलमण्डितः। भरद्वाजस्तुतपदो भरद्वाजसमाश्रितः। भरद्वाजाश्रमरतो भरद्वाजदयाकरः। मसारनीलरुचिरो मसारचरणोज्ज्वलः। मसारसारसत्कार्यो मसानां सुखभूषितः। माकन्दवनसञ्चारी माकन्दजनरञ्जकः। माकन्दानन्दमन्दारो माकन्दानन्दबन्धुरः। मण्डलो मण्डलाधीशो मण्डलात्मा सुमण्डलः। मण्डलेशो मण्डलान्त मण्डलार्चितमण्डलः। मण्डलावननिष्णातो मण्डलावरणीघनः। मण्डलस्थो मण्डलाग्र्यो मण्डलाभरणाङ्कितः। मधुदानवसंहर्ता मधुमञ्जुलवाग्भरः। मधुदानाधिकरतो मधुमङ्गलवैभवः। मधुचेदा मधुकरो मधुरो मधुराधिपः। मधुवारणसंहर्ता मधुसन्तानकारकः। मधुमासादिरुचिरो मधुमासविराजितः। मधुपुष्टो मधुतनुर्मधुगो मधुसंवरः। मधुरो मधुराकारो मधुराम्बरभूषितः। मधुरानगरीनाथो मधुरासुरभञ्जनः। मधुराहारनिरतो मधुराह्लाददक्षिणः। मधुराम्भोजनयनो मधुराधिपसङ्गतः। मधुरानन्दचतुरो मधुरारातिसङ्गतः। मधुराभरणोल्लासी मधुराङ्गदभूषितः। मृगराजवनीसक्तो मृगमण्डलमण्डितः। मृगादनो मृगपतिर्मृगारादिविदारणः। यज्ञप्रियो यज्ञवपुर्यज्ञसम्प्रीतमानसः। यज्ञसन्ताननिरतो यज्ञसम्भारसम्भ्रमः। यज्ञयज्ञो यज्ञपदो यज्ञसम्पादनोत्सुकः। यज्ञशालाकृतावासो यज्ञसम्भावितान्नकः। रसेन्द्रो रससम्पन्नो रसराजो रसोत्सुकः। रसान्वितो रसधरो रससेनो रसाकरः। रसजेता रसश्रेष्ठो रसराजाभिरञ्जितः। रसतत्त्वसमासक्तो रसदारपराक्रमः। रसराजो रसधरो रसेशो रसवल्लभः। रसनेता रसावासो रसोत्करविराजितः। लवङ्गपुष्पसन्तुष्टो लवङ्गकुसुमोचितः। लवङ्गवनमध्यस्थो लवङ्गकुसुमोत्सुकः। लतावलिसमायुक्तो लतारससमर्चितः। लताभिरामतनुभृल्लतातिलकभूषितः। वीरस्तुतपदाम्भोजो विराजगमनोत्सुकः। विराजभद्रमध्यस्थो विराजरससेवितः। वरदो वरसम्पन्नो वरो वरसमुन्नतः। वरस्तुतिर्वर्धमानो वरदृक्वरसम्भवः। वरदानरतो वर्यो वरदानसमुत्सुकः। वरदानार्द्रहृदयो वरवारणसंयुतः। शारदास्तुतपादाभ्यः शारदाम्भोजकीर्तिभृत्। शारदाम्भोजनयनः शारदाध्यक्षसेवितः। शारदापीठवसतिः शारदाधिवसन्नुतः। शारदावासदमनः शारदावासभासुरः। शतक्रतस्तूयमानः शतक्रतुपराक्रमः। शतक्रतुस्तमैश्वर्यः शतक्रतुमदापहः। सरचामधरः श्रीमान् सरसम्भववैभवः। हरवाण्डरकीर्तिश्रीः शरत्सारसरोचनः। शरसङ्गमसम्पन्नः शरमण्डलमण्डितः। शराधिकः शरदनः शरलालसरलालसः। शरद्भवसमाकारः शरयुद्धविशारदः। शरवृन्दावनरतिः शरसम्मतविक्रमः। षट्पदः षट्पदाकारः षट्पदावलिसेवितः। षट्पदाकारमधुरः षट्पदी षट्पदोद्भुतः। षडङ्गवेदविदुतः षडङ्गपदमेदुरः। षट्पद्मकवितावासः षड्बिन्दुरचितद्युतिः। षड्बिन्दुमध्यवसतिः षड्बिन्दुविशदीकृतः। षडाम्नायस्तूयमानः षडाम्नायान्तरस्थितः। षट्शक्तिमङ्गलकृतः षट्चक्रकृतशेखरः। सारसारसरक्ताङ्गः सारसारसरोचनः। सारदीप्तिः सारतनुः सारसाक्षकरप्रियः। सारदीपी सारकृपः सारसावनकृज्ज्वलः। सारङ्गसारदमनः सारकल्पितकुण्डलः। सारसारण्यवसतिः सारसारममेधुरः। सारगानप्रियः सारः सारसारसुपण्डितः। सद्रक्षकः सदामोदी सदानन्दनदेशिकः। सद्वैद्यवन्द्यचरणः सद्वैद्योज्ज्वलमानसः। हरिचेता हरिरथो हरिसेवपरायणः। हरिवर्णो हरिचरो हरिगो हरिवत्सलः। हरिद्रो हरिसंस्तोता हरिध्यानपरायणः। हरिकल्पान्तसंहर्ता हरिसारसमुज्ज्वलः। हरिचन्दनलिप्ताङ्गो हरिमानससम्मतः। हरिकारुण्यनिरतो हंसमोचनलालसः। हरिपुत्राभयकरो हरिपुत्रसमाञ्चितः। हरिधारणसान्निध्यो हरिसम्मोददायकः। हेतिराजो हेतिधरो हेतिनायकसंस्तुतः। हेतिर्हरिर्हेतिवपो हेतिहा हेतिवर्धनः। हेतिहन्ता हेतियुद्धकरो हेतिविभूषणः। हेतिदाता हेतिपरो हेतिमार्गप्रवर्तकः। हेतिसन्ततिसम्पूर्णो हेतिमण्डलमण्डितः। हेतिदानपरः सर्व हेत्युग्रपरिभूषितः। हंसरूपी हंसगतिर्हंससन्नुतवैभवः। हंसमार्गरतो हंसरक्षको हंसनायकः। हंसदृग्गोचरतनुर्हंससङ्गीततोषितः। हंसचेता हंसपतिर्हंसको हंसवाहनः। हंसराजहंसगमनो हंसराजसुपूजितः। हंसवेगो हंसधरो हंससुन्दरविग्रहः। हंसवत्सुन्दरतनुर्हंससङ्गतमानसः। हंसस्वरूपसारज्ञो हंससन्नतमानसः। हंससंस्तुतसामर्थ्यो हरिरक्षणतत्परः। हंससंस्तुतमाहात्म्यो हरिपुत्रपराक्रमः। क्षीरार्णवसमुद्भूतः क्षीरसम्भवभावितः। क्षीराब्धिनाथसंयुक्तः क्षीरकीर्तिविभासुरः। क्षणदानवसंहर्ता क्षणदानवसम्मतः। क्षणदाधीशसंयुक्तः क्षणदानकृतोत्सवः। क्षीराभिषेकसन्तुष्टः क्षीरपानाभिलाषुकः। क्षीराद्यभोजनासक्तः क्षीरसम्भववर्णकः। इत्येतत्कथितं दिव्यं सर्वपापप्रणाशनम् सर्वशत्रुक्षयकरं सर्वसम्पत्प्रदायकं सर्वसौभाग्यजनकं सर्वमङ्गलकारकं सर्वदारिद्र्यशमनं सर्वोपद्रवनाशनं सर्वशान्तिकरं गुह्यं सर्वरोगनिवारणम् अतिबन्धग्रहहरं सर्वदुःखनिवारकम् नाम्नां सहस्रमिति चक्रराजस्य सत्पतेः नामानि हेतिराजस्य ये पठन्तीह मानवाः तेषां भवन्ति सकलाः सम्पदो नात्र संशयः। इति अहिर्गुह्यसंहितायां तन्त्ररहस्ये व्यासनारदसंवादे श्रीसुदर्शनसहस्रनामस्तोत्रम्।